बाहुं सहस्रमभिलिम्नित सायुधन्तं गिरिमेखलं मुदित घोरससेनमारं दानादिदं विधिना जितवामुनीन्दो तं तेजसा भवतु ते जयमङ्गलानि तेजसा भवतु ते जयमङ्गलानि। मारातिरेकमभियुज्जित सब्बरतिं घोरं पनालवकमख मतद्धयखं खन्ति स्फुरन्त विधिना जितवामुनीन्दो तेजसा भुवतु ते जयमङ्गलानि तेजसा भवतु ते जयमङ्गलानि। नालागिरि गजवरम् अतिमत्तभूतं दावर्गिचक्रमसनीव सुदारुणन्तम् मेत्तं भुसेक विधिना जितवामुनीन्दो तं तेजसा भवतु ते जयमङ्गलानि तं तेजसा भवतु ते जयमङ्गलानि। उक्खित्तखड्गमतिहत्थ सुदारुणन्तं धावन्ति योजन पथङ्गुलिमालवन्तम् इद्धिभिसङ्खत मनोजितवामुनीन्दो तं तेजसा भवतु ते जयमङ्गलानि तं तेजसा भवतु ते जयमङ्गलानि। कत्वानुकट्ठ मुदरम् इव गभ्भिनीया चिञ्चाय दुःखवचनं जनकाय मज्जे सन्तेन सोमविधिना जितवामुनीन्दो तं तेजसा भवतु ते जयमङ्गलानि तं तेजसा भवतु ते जयमङ्गलानि। सत्यं विहाय मतिसज्जकवादकेतम् वादाभिरोपितमनम् अति अन्धभूतम् पङ्यापदीप जलितो जितवामुनीन्दो तं तेजसा भवतु ते जयमङ्गलानि
तेजसा भवतु ते नन्दोपनन्द भुजगं विभुदं महिद्धिम् पुत्रेण थेरभुजगेन दमापयन्तो इद्धूपदेशु विधिना जितवानिन्दो तं तेजसा भवतु ते जयमङ्गलानि तेजसा भवतु ते जयमङ्गलानि दुर्गाहदिद्धि भुजगेन सुदक्षहत्थम् ब्रह्मं विशुद्धि ज्युतिमेद्धि बकाभिधानम् याणागदेन विधिनाเวลา 10 นาฬิกาฟังธรรมะกับสาระดีๆ FM 102